ఓం శ్రీమాత్రే నమః. మూక పంచశతిలోని పాదారవింద శతకం 19వ శ్లోకం నుంచి. శివే పాసాయేతాం అలఘునితమః కూపకుహరే దినాదీసాయేతాం మమ హృదయ పాధోజ విపినే నభోమాసాయేతాం సరస కవితారీతి సరితి त्वदीयौ कामाक्षी प्रसृतकिरणौ देवि चरणौ निशक्तं श्रुत्यन्ते नयनमिव सद्रुत्तरुचिरैः समैर्जुष्टं शुद्धैरधरमिव रम्यैर्द्विजगणैः शिवे वक्षो जन्मद्वितीयमिव मुक्तश्रितमुमे त्वदीयं कामाक्षी प्रणतशरणं नौमि चरणं नमस्य संसज्जन्नमुचि परिपन्थि प्रणयिनी निसर्गप्रेङ्कोळत्कुरलकुलकाला हि सबले न कच्छाया दुग्धो दधि पयसि ते वैद्रुमरुचां प्रचारं कामाक्षी प्रचुरयति पादाब्जसुषमा कदा दूरीकर्तुं कटुदुरितकाकोलजनितं महन्तं सन्तापं मदनपरिपन्थि प्रियतमे क्षणात्ते कामाक्षी त्रिभुवनपरितापहरणे पटीयान् संलप्स्ये पदकमलसेवामृतरसं ययोः सान्ध्यां रोचिः सततमरुणिं निःस्पृहयते ययोश्चान्द्रिकान्तिः परिपतति दृष्ट्वा नखरुचिं ययोः पाकोद्रेकं पिपठिषति भक्त्या किसलयं हृदिम्नः कामाक्ष्याः मनसि चरणौ तौ तनुमहे जगन्नेधं नेदं परमिति परित्यज्य यतिभिः कुशाग्रेयस्वान्तैः कुशलद्विषणैः सहस्रचरणौ गवेष्यां कामाक्षी ध्रुवमकृतकानां गिरिसुते गिरामैधं पर्यं तव चरणपद्मं विजयते. ఓం శ్రీమాత్రే నమః. మూక పంచశతిలోని పాదారవింద శతకం 19 నుంచి 24 శ్లోకాలు. ఓం శ్రీమాత్రే నమః.